नमस्ते प्रिय प्रेक्षकाः। अत्र भगवता वेदव्यासेन विरचितायाः भगवद्गीतायाः सांख्ययोगमिति द्वितीय अभ्यासात् समुद्धृतः षोडशः श्लोकः अहमत्र पठामि। नासदो विद्यते भावो नाभावो विद्यते सदः उभयोरपि दृष्टोऽन्तस्तनयोस्तत्त्वदर्शिभिः। अतः श्लोकस्य पदच्छेदः न असदः विद्यते भावः न अभावः विद्यते सदः उभयोः अपि दृष्टः अन्तः तु अनयोः तत्त्वदर्शिभिः। अनन्तरं श्लोकस्य अन्वयः असदः भावः न विद्यते सदः अभावः च न विद्यते अनयोः उभयोः अपि अन्तः तु तत्त्वदर्शिभिः दृष्टः। अथ श्लोकस्य सारांशः असदः सत्त्वमिति भावः नास्ति सत्त्वस्य असत्त्वमिति अवस्था च नास्ति अनयोः उभयोः परमार्थस्थितिश्च तत्त्ववेदिभिः ज्ञाता च। धन्यवादः।